निगमाय सुकर्म बोधिने मुनये जैमिने च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने श्री गुरुभ्यो नमः। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयम् प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। एतावता शब्दभावनायाः साध्याकाङ्क्षा करणाकाङ्क्षा इति आकाङ्क्षाद्वयं दृष्टम्। तृतीयाकाङ्क्षा भवति इति कर्तव्यताकाङ्क्षा, तस्याः विचारः प्रचलति। इति कर्तव्यताकाङ्क्षायां प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन सम्बध्यते। तच्च प्राशस्त्यज्ञानं वायुर्वै क्षेपिष्ठादेवता इत्याद्यर्थवादैः जन्यते। ते हि अर्थवादाः स्वार्थप्रतिपादने प्रयोजनम् अलभमानाः लक्षणया कृतोः प्राशस्त्यं प्रतिपादयन्ति। स्वार्थमात्रपरत्वे आनर्थक्यप्रसङ्गात् न च इष्टापत्तिः अध्ययन विद्युपातत्वेन आनर्थक्यानुपपत्तेः। तथा हि स्वाध्यायो अध्येतव्यः इति अध्ययनविधिः सकलस्य वेदस्य अध्ययनकर्तव्यतां बोधयन् सर्वः वेदः प्रयोजनवदर्थपर्यवसायी इति सूचयति। निरर्थकस्य अध्ययनानुपपत्तेः स च वेदः विधि मंत्र नामधेय निषेध अर्थवादात्मकः। तत्र विधिः प्रयोजनवदर्थविधानेन अर्थवान्, स च अप्राप्तम् अर्थं विदत्ते। यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति विधिः अप्राप्तं प्रयोजनवद्धोमं विदत्ते। अग्निहोत्र होमेन स्वर्गं भावयेत् इति ग्रन्थस्य पंक्तिः। वयमिदानीं चित्रमुखेन अर्थं पश्यामः। शब्दभावनायाः तृतीयाकाङ्क्षा भवति इति कर्तव्यताकाङ्क्षा। इति कर्तव्यताकाङ्क्षायाम् अर्थवादज्ञाप्य प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वेति। प्राशस्त्यज्ञानम् इति कर्तव्यता भवति। तच्च प्राशस्त्यज्ञानं केन लभ्यते इत्युक्ते अर्थवादेन लभ्यते। अर्थवादस्य इदमेव कार्यं विधेयस्य स्तुतिसमर्पणम् अथवा निषेध्यस्य निंदा समर्पणम्। एवं अर्थवादेन लभ्यमानं प्राशस्त्य ज्ञानम् इति कर्तव्यतात्वेन अन्वेति। अर्थवादस्य उदाहरणं भवति वायुर्वै क्षेपिष्ठा देवता इति। अस्य अर्थवादस्य शक्यार्थः भवति वायुः शीघ्रगामिनी देवता इति, परन्तु प्रशस्तः इत्यर्थः लक्षणया स्वीक्रियते। मीमांसकाः वाक्येपि लक्षणं स्वीकुर्वन्ति। एवं संपूर्ण अर्थवादवाक्यस्य अर्थः कः इत्युक्ते प्रशस्तः इति। विधिवाक्य विहितः यागः प्रशस्तः इत्यर्थः विध्येकवाक्यतापन्नस्य अर्थवादस्य संभवति। अध्ययनविधिः स्वाध्यायो अध्येतव्यः इति अध्ययनविधिः। स्वस्य अध्यायः स्वाध्यायः, स्वं नाम स्वकुलपरम्परा इति। अध्यायः अधीयते इति अध्यायः अर्थात् वेदशाखा। अध्ययनं नाम गुरुमुखोच्चारणपूर्वक शिष्य अनुच्चारणम्। एवञ्च स्वाध्यायः इति पदस्य अर्थः भवति स्वकुलपरम्परागता वेदशाखा इति। एवं तादृशशाखायाः अध्ययनं कर्तव्यम् इति अध्ययनविधिः विधत्ते। परन्तु विधिः निरर्थकस्य विधानं न करोति। अतः अध्ययनविधिना विहितस्य वेदाध्ययनस्यापि प्रयोजनमस्ति इति ज्ञायते। सर्वः वेदः प्रयोजनवदर्थवान् इत्यपि अध्ययनविधिः सूचयति। वेदस्य पञ्चभागाः सन्ति। विधिः, मन्त्रः, नामधेयं, निषेधः, अर्थवादः इति। पञ्च अपि वेदस्य विभागाः धर्ममेव बोधयन्ति। सर्वस्यापि वेदभागस्य प्रयोजनमस्ति, अर्थवादभागस्यापि प्रयोजनमस्ति इति ज्ञायते। विधिः अप्राप्तार्थबोधकः वेदभागः, अज्ञातार्थज्ञापकः वेदभागः इति लक्षणम्। विधिः अप्राप्तमर्थं विदत्ते, प्रयोजनवन्तम् अर्थं विदत्ते इति विधेः कार्यद्वयम्। अप्राप्तार्थविधानम् अर्थात् अज्ञातार्थविधानम् एवं प्रयोजनविशिष्ट पदार्थविधानम् इति। उदाहरणं भवति अग्निहोत्रं जुहुयात् स्वर्गकामः इति। अग्निहोत्रम् इति होमविशेषः। सः होमः
स्वर्गोद्देशेन विहितः, सः अज्ञातः, एवं फलोद्देशेन विहितः अज्ञातश्च वर्तते इत्यतः एतादृश अग्निहोत्र विधायकं वाक्यं विधिवाक्यं भवति। अग्निहोत्र होमः पूर्वम् अप्राप्तः, अनेन वाक्येनैव अप्राप्तः होमः विधीयते। अप्राप्तस्य पदार्थस्य साधनत्वेन अन्वयः, एवम् अग्निहोत्र होमेन इति अन्वयो भवति। फलस्य साध्यत्वेन अन्वयः, स्वर्गम् इति अन्वयो भवति। प्रत्ययार्थः भावना, भावयेत् इति अन्वयः। जुहुयात् इत्यत्र हू धातुः वर्तते। धात्वर्थः होमः, होमस्य अप्राप्तत्वा साधनत्वेन अन्वयः। एवञ्च अग्निहोत्र होमेन स्वर्गं भावयेत् इति वाक्यार्थः भवति। इदानीं ग्रन्थस्य पंक्तिं पश्यामः। इति कर्तव्यताकाङ्क्षायां प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन सम्बध्यते। शब्दभावनायां तृतीयाकाङ्क्षा भवति इति कर्तव्यताकाङ्क्षा। तस्याम् आकाङ्क्षायाम् अर्थवादेन ज्ञाप्यं प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन सम्बध्यते, इति कर्तव्यतात्वेन अन्वयति। तर्हि शब्दभावनायाः इति कर्तव्यताकाङ्क्षायां कस्य अन्वयः इत्युक्ते प्राशस्त्यज्ञानस्य अन्वयः। प्राशस्त्यज्ञानं कस्मात् लभ्यते इत्युक्ते वायुर्वै क्षेपिष्ठा देवता इत्याद्यर्थवादैः जन्यते। अर्थवादस्य अर्थः भवति प्राशस्त्यम् इति। उदाहरणार्थम् एकः अर्थवादः भवति वायुर्वै क्षेपिष्ठा देवता। वै नाम प्रसिद्धार्थे अस्ति, वायुः वायुदेवता, वै प्रसिद्धं क्षेपिष्ठा देवता, क्षेपिष्ठा देवता इति, क्षिप्रगामिनी देवता इति। एवम् अर्थवादस्य अर्थः। ते हि अर्थवादाः स्वार्थप्रतिपादने प्रयोजनम् अलभमानाः लक्षणया कृतोः प्राशस्त्यं प्रतिपादयन्ति। अर्थवादवाक्यानि किं कुर्वन्ति इत्युक्ते वस्तुतः पूर्वं स्वार्थं प्रतिपादयन्ति, अर्थात् शक्यार्थं प्रतिपादयन्ति, परन्तु शक्यार्थे स्वीक्रियमाणे किमपि प्रयोजनं न लभ्यते। कुतः इत्युक्ते वायुः क्षिप्रा देवता, शीघ्रगामिनी देवता इति ज्ञातार्थबोधने प्रयोजनं किमपि नास्ति। अतः प्रयोजनम् अलभमानाः लक्षणया कृतोः प्राशस्त्यं प्रतिपादयन्ति। लक्षणावृत्त्या कृतोः अर्थात् यागस्य प्राशस्त्यं प्रतिपादयन्ति, स्तुतिं प्रतिपादयन्ति। अयं यागः प्रशस्तः इत्यर्थं प्रतिपादयन्ति, बोधयन्ति। लक्षण बोध्यसम्बन्धो लक्षण, जाप्यसम्बन्धो लक्षण इति मीमांसकैः स्वीक्रियते। एवं तया लक्षणावृत्त्या अर्थवादाः प्राशस्त्यं प्रतिपादयन्ति। स्वार्थमात्रपरत्वे आनर्थक्यप्रसङ्गात् अर्थवादानाम् अर्थः शक्यार्थ एव इति स्वीक्रियमाणे आनर्थक्यं भवति, वैयर्थ्यं भवति। न च इष्टापत्तिः अर्थवादानां वैयर्थ्यं भवतु इति प्रश्नः कर्तुं न शक्यः। अध्ययनविद्युपातत्वेन आनर्थक्यानुपपत्तेः, अध्ययनविधिना अर्थवादस्यापि अध्ययनं विहितम् इत्यतः अर्थवादः व्यर्थः भवतु इति आक्षेप्तुं न शक्यते। तथा हि तस्य विवरणं क्रियते। स्वाध्यायो अध्येतव्यः इति अध्ययनविधिः सकलस्य वेदस्य अध्ययनकर्तव्यतां बोधयन्। स्वाध्यायो अध्येतव्यः इति कश्चन विधिः वर्तते, सः विधिः अध्ययनं विधत्ते, अतः अध्ययनविधिः इति अस्य विधेः नाम। स्वस्य अध्यायः स्वाध्यायः अर्थात् स्वकुलपरम्परागता वेदशाखा इत्यर्थः। अत्र स्वं पदं स्वकुलपरम्परां बोधयति। अधीयते इति अध्यायः अर्थात् वेदशाखा, एवञ्च स्वाध्यायः नाम स्वकुलपरम्परागता वेदशाखा इति। अध्येतव्यः एतादृशशाखायाः अध्ययनं कर्तव्यम् इति विदत्। एवम् अध्ययनकर्तव्यतां बोधयन् सर्वः वेदः प्रयोजनवदर्थपर्यवसायी। सर्वस्यापि वेदस्य अर्थः अस्ति, अर्थोऽपि प्रयोजनवान् इति बोधयति, इति सूचयति। निरर्थकस्य अध्ययनानुपपत्तेः। यदि अर्थवादस्य यः अर्थः भवति सः अर्थः निरर्थकश्चेत् अर्थवादस्य अध्ययनमेव न सम्भवति। यस्मात् कारणात् अर्थवादः अध्ययनविषयत्वेन विहितः, तस्मात् कारणात् अर्थवादस्य अर्थोऽपि अस्ति, अर्थस्यापि प्रयोजनमस्ति इति ज्ञायते।
एवञ्च शक्यार्थे स्वीक्रियमाणे अर्थवादः व्यर्थः स्यात्, अतः लक्ष्यार्थः स्वीक्रियते। लक्ष्यार्थे स्वीक्रियमाणे यागस्य विधेयस्य प्राशस्त्यं ज्ञायते। स च वेदः विधिमन्त्र नामधेय निषेध अर्थवादात्मकः। वेदस्य पञ्चभागाः सन्ति, विधिः, मन्त्रः, नामधेयं, निषेधः, अर्थवादः इति। तत्र विधिः प्रयोजनवदर्थविधानेन अर्थवान्। वेदस्य यः भागः अस्ति, विधिः अस्ति, सः अर्थवान्, प्रयोजनवान्। कथं प्रयोजनवान् इत्युक्ते प्रयोजनवदर्थविधानेन। प्रयोजनं नाम फलं, फलवत् अर्थात् फलवान् यः अर्थः यागादिरूपः, तादृश अर्थस्य यागादिरूपपदार्थस्य विधानेन सः सार्थको भवति। स च अप्राप्तम् अर्थं विदत्ते। विधिः अज्ञातम् अर्थं विदत्ते। सर्वदा विधिः किं करोति, कीदृशपदार्थस्य विधानं करोति इत्युक्ते अज्ञातस्यैव अर्थस्य विधानं करोति। यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति विधिः। अयं विधिः भवति। अग्निहोत्र होमः कर्तव्यः स्वर्गरूपफलाय इति विधत्ते। अयं विधिः अप्राप्तं प्रयोजनवद्धोमं विधत्ते। अप्राप्तं विधत्ते, प्रयोजनवद्धोमं विधत्ते। यः होमः अप्राप्तः प्रयोजनवांश्च यः वर्तते तादृशम् अर्थं विदत्ते। तदा च वाक्यार्थः कः इत्युक्ते अप्राप्तस्य साधनत्वेन अन्वयः, प्राप्तस्य साध्यत्वेन अन्वयः। एवञ्च अग्निहोत्र होमेन स्वर्गं भावयेत् इति शाब्दबोधो भवति। सर्वेभ्यः धन्यवादाः।